समुद्रतीरे वीणा तस्याः पितरौ च समुद्रतीरं गच्छन्ति तत्र वीणा ऊर्मिकाः दृष्ट्वा अतीव सन्तोषम् अनुभवति सा सिकतायां धावति तस्याः पित्रा सह कन्दुकमपि क्रीडति सा समुद्रतीरे उपविश्य सिकताभिः प्रासादान् गोपुराणि च रचयति यदा सा रचयति तदा समुद्रजलं पुरतः आगत्य तान् नाशयति तद्दृष्ट्वा सा हसति सा तस्याः मात्रा सह जले तिष्ठति तस्याः माता वदति मम हस्तं सम्यक् गृहाण इति जले तिष्ठन्ती सा कर्कटकान् पश्यति ते जलात् आगत्य सिकतायां रन्ध्राणि खनन्ति अनन्तरं वीणा समुद्रतीरे पयोहिमं खादति तस्याः मातापितरौ नारिकेलोदकं पिबतः गृहगमनात् पूर्वं सा वागोल आपणिकात् एकं रक्तं वागोलं क्रीणाति समुद्रतीरे सम्यक् कालं यापयित्वा वीणा आनन्देन गृहं गच्छति